नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः कर्मयोगमिति तृतीय अध्यायात् समुद्धृतः 42तमः श्लोकः अहमत्र पठामि। भवन्तः श्लोकमिमं शृण्वन्तु। इन्द्रियाणि पराण्याहुः इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिः यो बुद्धे परदस्तु सः। अतः श्लोकस्य पदच्छेदः इन्द्रियाणि पराणि आहुः इन्द्रियेभ्यः परं मनः मनसः तु परा बुद्धिः यो बुद्धेः परतः तु सः। अनन्तरं श्लोकस्य अन्वयः इन्द्रियाणि पराणि आहुः इन्द्रियेभ्यः परं मनः मनसः तु परा बुद्धिः यो बुद्धेः परतः तु सः। अथ श्लोकस्य सारांशश्च इन्द्रियाणि शरीरादिभ्यः उत्कृष्टानि इत्याहुः। इन्द्रियेभ्यः उत्कृष्टं भवति मनः मनसः उत्कृष्टो भवति बुद्धिः बुद्धेः उत्कृष्टः भवति आत्मा च। धन्यवादः।